गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे, हे नाथ नारायण वासुदेव। अनन्त वैकुण्ठ मुकुन्द कृष्ण गोविन्द दामोदर माधवेति, गोपाल दामोदर माधवेति। गोविंद गोपाल भगवान की, श्रीमद् भागवत महापुराण की, गर्ग गोत्रीय समस्त कुलपितृहरु की। अथैकोनत्रिंशोऽध्यायः। गोप्य ऊचुः, जयति तेऽधिकं जन्मना व्रज श्रयत इन्दिरा शाश्वतत्र हि दयित दृश्यतां दिक्षु तावका त्वयि गृतासवस्त्वं विचिन्वते। शरदुदासये साधु जात सत सरसिजोदर श्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरद निघ्नतो नेह किं वद। विषजलाप्ययाद व्याल राक्षसाद वर्षमारुतात् वैद्युतानलार वृषभयात्मजात विश्वतो भया दृशवते वयं रक्षितामहो। न खलु गोपिका नन्दनो भवा नखिल देहिनामन्तरात्मदृक् विघनसार्थितो विश्वगुप्तये सखौ देवान् सात्वतां कुले विरचिता भयं वृष्णिधूर्यते चरणमीयुषां संसृतेर्भयात् करसरोरुहं कान्तकामदं शिरसि धेयिना श्रीकरग्रहं व्रजजनार्तिहन् वीरयोषितां निजननस्मया ध्वंसनस्मिता। भज सखे भवत किङ्करिष्मनो जलरुहाननं चारुदर्शय प्रणत देहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिफणार्पितं ते पदाम्बुजं कृणुकुशे चुना क्रन्दिरिच्छयम् मधुरया गिरा वल्कुवाक्यया बुधमनोज्ञया पुष्करीक्षणां विधिकरीरिमा वीरमुह्यति रसरसीधुना प्याययस्वनः। तव कथामृतं तप्तजीवनं कबिर्पीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जनाः। प्रसितं प्रिया प्रेम वीक्षणं विहरणं च ते ध्यानमङ्गलं रसि संविदो यारिदि स्पृशा कुहकनो मना क्षोभयन्ति। चलसि यद् व्रजान् चारयन् पशुन् नलिन सुन्दरं नाथ ते पदं शिलतृणाङ्कुरैः सीदतीति न कलिलतां मना कान्त गच्छति। दिनपरीक्षै नीलकुन्तलैर्वररुहाननं बिभ्रदावृतं घनरजस्सलं दर्शयन् मुहुर्मनसि न स्मरं वीरयक्षसि। प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं सन्तमं च ते रमणनस्वनेस्तर्पयादिहन् सुरतवर्धनं शोकनाशनं स्वरितवेणुना सुष्ठुचुम्बितम् इतररागवीस्मारणं नृणां वितर वीरत वीरनास्ते धरामृतम्। अटति यद्भवान्निकाननं त्रुटियुगायते त्वामपश्यताम्। कुटिलकुन्तलं श्रीमुखं च ते जड उद्वीक्षतां पक्ष्मकीदृशां। पतिसुतान्वया भ्रातृबान्धवा नति विलङ्घ्यते त्यच्युता गता। गतिविदस्तवो गीतमोहिता कितवयोषिता कस्त्यजिन्निशि। राशि संविदं ऋक्षयोदयं प्रसिताननं प्रेमवीक्षणं। बृहदुरास्त्रियो वीक्ष्य धामते मूरतिस्पृहा मुह्यते मनः। ब्रजवनौकसां व्यक्तिरङ्गते वृजिनहन्त्र्यलं विश्वमङ्गलं। त्यजमनाचनास्त्वत्स्पृहात्मनां स्वजनसुधृजां यन्निषूदनं। यतेषु दातचरणं गुरुहं स्तनेषु हितासनै प्रियदधि मयि कर्कशेषु। तेनाटवीमटसि तदप्यथ तेन किंचिद् कुर्पादिभिर्भ्रमति धीर्भवदायुषां नः। जय जय श्रीमद्भागवते महापुराणे पारमसंतस्कन्ध पूर्वादि रासक्रीडायां गोपीगीतं नामैकत्रिंश हरये नमः। कृष्णाय वासुदेवाय हरये प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति गोपाल दामो गोविंद गोपाल भगवान की, श्रीमद् भागवत महापुराण की, हरे कृष्ण कुलपत्री हरु की।